देवानां गमनार्थं रक्षसाम् आदौ घण्टारवं नित्यं देवता पाललाञ्छनम् विष्णुशक्तिसमुत्पन्ने शङ्खवर्णे महीतले अनेकरत्नसम्पन्ने भूमिदेवि नमोऽस्तुते त्वया धृता लोका देवि त्वं विष्णुना धृता पञ्चधारय मां देवि पवित्रं गुरुजासनम् दीक्षतौष्ट्रमहाकाय कल्पान्तदहनोपमा भैरवाय नमस्तुभ्यमनुज्ञां गातुमर्हसि सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नाधोरणाधिपः ओमरेन्द्रगणाध्यक्षः पालचन्द्रो गजाननः बालशैलानि नामानि अपरे शृणुयादपि विद्यारम्भे विवाहेत प्रवेशे नृत्यमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये देवलग्नं सुरेन्द्रदेव ताराबलचन्द्रबलन्द्रदेव विद्याबलन्द्रैवबलन्द्रदेव लक्ष्मीपदे जयङ्घ्रीं स्मरामि ॐ श्रीलक्ष्मीनारायणाभ्यां नमः ॐ श्रीउमामहेश्वराभ्यां नमः ॐ श्रीवाणीहिरण्यगर्भाभ्यां नमः ॐ श्रीसीतारामाभ्यां नमः ॐ श्रीसजीपुरन्दराभ्यां नमः ॐ श्रीरुन्धयेवसिष्ठाभ्यां नमः ॐ दुर्गायै नमः ॐ गणपतये नमः ॐ क्षेत्रपालाय नमः ॐ वास्तुपुरुषाय नमः ॐ मातृभ्यो नमः ॐ पितृभ्यो नमः ॐ गुरुभ्यो नमः ॐ आचार्येभ्यो नमः ॐ विष्णुदेवताभ्यो नमः ॐ गुरुदेवताभ्यो नमः ॐ ग्रामादिदेवताभ्यो नमः ॐ सर्वेभ्यो देवेभ्यो नमः ॐ सर्वाभ्यो देवताभ्यो नमः ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः ॐ श्रीमद्भगवद्बोधायनाचार्येभ्यो नमः प्रारम्भकालस्तु मुहूर्तमस्तु भवन्तो भ्रुवन्तो प्रारम्भकालस्तु मुहूर्तमस्तु विष्णोः विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्रीहरेः श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतखण्डे भारतवर्षे महामेरोः शुभदक्षिणे पार्श्वे श्रीमद्गोदावर्याः शुभदक्षिणे तीरे बौद्धावतारे रामक्षेत्रे सख्यपर्वते कल्याणनगर्याम् अस्मिन् वर्तमानकालविमहारिके प्रभवानि 6 संवत्सराणामध्ये श्रीविलम्बिनामसंवत्सरस्य उत्तरायणे ऋतौ माघमासे कृष्णे पक्षे अद्य चतुर्दश्यां तिथौ वासरः वासरस्तु इन्दुवासरयुक्तायाम् एवं गुणविशेषविशिष्टायाम् पुण्यायां पुण्यकाले महापुण्यशुभतिथौ ब्रह्मणाम् ब्रह्मणस्पतः न शृण्वन्नोतिभिस्येदसादनम् वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्मृताः कुक्षोदसागराः सर्वे सप्तद्वीपा वसुन्धरा
ऋग्वेदोऽथयजुर्वेदः सामवेदोऽह्यधर्मणः अङ्गैश्वहिता सर्वे कलशन्तु समाश्रिताः अत्र गायत्री सावित्री शान्तिः पुष्टिकरी तथा आयातुदेव पूजार्थम् दुरितक्षयकारकाः सर्वे समुद्रा सरितस्तीर्थानि जलधाराः गङ्गे जयमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरि जलेऽस्मिन् सन्निधिम् कुरु धर्मप्रदशकलात्मने नमः ॐ अर्कमण्डलाय अर्थप्रदद्वादशकलात्मने नमः प्रणवे नमो इति रमापूर्या ॐ सोममण्डलाय कामप्रदषोडशकलात्मने नमः चक्रमुद्र्या संरक्ष्य सुरभिमुद्र्या मृदीकृत्य आरुष्यमुद्र्या निर्विशीकृत्य शङ्खमुद्राम् प्रदर्श्य ॐ पम्पाञ्जन्याय विद्महे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात् शङ्खतीर्थम् कलशोदके किञ्चित् निक्षिप्य पूजोपकरणम् सम्प्रोक्ष्य देवस्य मूर्ध्नि प्रोक्ष्य आत्मानम् प्रोक्ष्य शङ्खमध्ये स्थितम् रामिरम् केशवोपरि अङ्गलग्नमनुष्याणाम् ब्रह्महत्यायुधम् दहेत् पुनः शङ्खे जलम् पूरयित्वा देवस्य दक्षिणदिग्भागे स्थापयेत् वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरस्य परः स महेश्वरः तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्रः सोऽक्षरः परमः स्वराट् ॐ अतलाय नमः ॐ विदलाय नमः ॐ सुदलाय नमः ॐ तलातलाय नमः ॐ रसातलाय नमः ॐ महातलाय नमः ॐ पातालाय नमः ॐ भूर्लोकाय नमः ॐ भुवर्लोकाय नमः ॐ सुवर्लोकाय नमः ॐ महर्लोकाय नमः ॐ जनोलोकाय नमः ॐ तपोलोकाय नमः ॐ सत्यलोकाय नमः ॐ चतुर्दशभुवनाधीश्वराय नमः उत्तरदक्षिणेश्वराय नमः इति विसर्जयेत् इत्यात्मार्चनम् अथ मण्डपार्चनम् ॐ यक्षेभ्यो नमः ॐ ऋषेभ्यो नमः ॐ अप्सरेभ्यो नमः ॐ गन्धर्वेभ्यो नमः ॐ किन्नरेभ्यो नमः ॐ गोभ्यो नमः ॐ देवमातृभ्यो नमः ॐ मण्डपाशिलदेवताभ्यो नमः जलगन्धादिपदारपूजाम् समर्पयामि अथ द्वारपालपूजाम् करिष्ये ॐ पूर्वद्वारे द्वारश्रे नमः धात्रे नमः विधात्रे नमः ॐ दक्षिणद्वारे द्वारश्रे नमः चण्डाय नमः प्रचण्डाय नमः ॐ पश्चिमद्वारे द्वारश्रे नमः जयाय नमः जयाय नमः ॐ उत्तरद्वारे द्वारश्रे नमः शङ्खनिधये नमः पुष्पनिधये नमः द्वारपालपूजाम् समर्पयामि ॐ भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् श्रीसूर्याय नमः आवाहयामि स्थापयामि पूजयामि ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् श्रीमन्महागणपतये नमः आवाहयामि स्थापयामि पूजयामि ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् श्रीदुर्गायै नमः आवाहयामि स्थापयामि पूजयामि ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् श्रीसाम्ब सदाशिवाय नमः आवाहयामि स्थापयामि पूजयामि ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् श्रीमन्महाविष्णवे नमः आवाहयामि स्थापयामि पूजयामि आवाहितः श्रीसूर्यगणपत्यम्बिका शिवविष्णुदेवताभ्यो नमः ध्यायामि ध्यानम् समर्पयामि आवाहयामि रत्नसिंहासनम् समर्पयामि आधारविन्दयोः पाद्यम् समर्पयामि हस्तयोः अर्घ्यम् समर्पयामि मुखारविन्दे आचमनीयम् समर्पयामि ॐ क्षीरे सोमाय नमः सोमम् आवाहयामि स्थापयामि पूजयामि ॐ
ॐ दधिने वायवे नमः वायुमावाहयामि स्थापयामि पूजयामि ॐ कृतेर्वे नमः वैन्मावाहयामि स्थापयामि पूजयामि ॐ धुने विश्वेभ्यो देवेभ्यो नमः विश्वान् देवानावाहयामि स्थापयामि पूजयामि ॐ शर्करायां सवित्रे नमः सवितारमावाहयामि स्थापयामि पूजयामि आवाहित पञ्चद्रव्यदेवताभ्यो नमः जलगन्धादिपदारपूजां समर्पयामि आदौ मदापकर्षणस्नानं करिष्ये ॐ आपोहिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे योमः शिवतमो रसस्तस्य भाजयते हनः वृषदेव मातरः तस्मादरङ्गमामवो यस्य क्षयाय जिन्वता आपो जनयथा जनः अलापकर्षणस्नानं समर्पयामि स्नापयिष्ये ॐ आप्यायस्व समेतु ते विश्रुतः सोमवृष्टियम् भवावाजस्य सङ्गथे क्षीरस्नानं समर्पयामि ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादिभवे भवस्व माम् भवोद्भवाय नमः शुद्धोदकस्नानं समर्पयामि तद्ध्ना स्नापयिष्ये ॐ दधिग्रान्नो अकारिषं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्मनायोगुंशितारिषत् दधिस्नानं समर्पयामि ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः शुद्धोदकस्नानं समर्पयामि क्षितेन स्नापयिष्ये ॐ शुक्रमसि ज्योतिरसि तेजोऽसि देवो वस्सवितोत्पुनात्मच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः जलस्नानं समर्पयामि ॐ अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः शुद्धोदकस्नानं समर्पयामि मधुना स्नापयिष्ये ॐ मधुवातारुतायते मधुक्षरन्ति शनिभवः माध्वेर्नः सन्तोषेः मधुनक्रमुदोषसि मधुमत्वार्थिमगुम्रजः मधुर्द्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम्रस्तु सूर्यः माध्वीर्गावो भवन्तु नः मधुस्नानं समर्पयामि ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् शुद्धोदकस्नानं समर्पयामि शर्करया स्नापयिष्ये ॐ स्वादुःपवस्तु दिव्याय जन्मने स्वादुरिन्द्राय सुहाम्ये स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमाङ्गदाभ्यः शर्करास्नानं समर्पयामि ॐ ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो शुद्धोदकस्नानं समर्पयामि अथ महाभिषेके विनियोगः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टवागुंसस्तनोभिः विषेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि
त्वमेव सर्वम् खल्विदम् ब्रह्मासि त्वम् साक्षादात्मासि नित्यम् ऋतम् वच्मि सत्यम् वच्मि अवत्वम् माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो माम् पाहि पाहि समन्तात् त्वम् वाङ्मयस्त्वम् चिन्मयः त्वमानन्दमयस्त्वम् ब्रह्ममयः त्वम् सच्चिदानन्दाद्वितीयोऽसि त्वम् प्रत्यक्षम् ब्रह्मासि त्वम् ज्ञानमयो विज्ञानमयोऽसि सर्वम् जगदिदम् तत्त्वो जायते सर्वम् जगदिदम् तत्त्वस्तिष्ठति सर्वम् जगदिदम् दैलयमेष्यति सर्वम् जगदिदम् दयप्रत्येति त्वम् भूमिरापो नलो निलो नभः त्वम् चत्वारि वाक्पदानि त्वम् गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वम् देहत्रयातीतः त्वम् कालत्रयातीतः त्वम् मूलाधारस्थितोऽसि नित्यम् त्वम् शक्तित्रयात्मकः वायुयोगिनो ध्यायन्ति नित्यम् त्वम् ब्रह्मा त्वम् विष्णुस्त्वम् रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमास्त्वम् ब्रह्मभूर्भुवस्सुवरो गणादीम् पूर्णमुच्चार्य वर्णादीम् सदनन्तरम् मनस्सारः परतलः अर्धेन्दुलसितम् तारेण रुद्धम् एतत्तव मनस्वरूपम् ककारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः ऋषिर्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तम् चतुरहस्तम् पाशमङ्कुशधारिणम् रथम् च वरदम् हस्ते विधानम् मोषकध्वजम् रक्तम् लम्बोदरम् शूर्पकर्णकम् रक्तवाससम् रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनम् देवम् जगत्कारणमच्युतम् आविर्भूतम् च शिष्यादो प्रकृते पुरुषात्परम् एवम् ध्यायति यो नित्यम् स योगी योगिनाम् वरः नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुरम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः तथात्मनि देवता स्थापयेत् प्रजनने ब्रह्मा तिष्ठतो आदयोर्विष्णुस्तिष्ठतो हस्तयोर्हरस्तिष्ठतो बाह्वोरिन्द्रस्तिष्ठतो हृदये अग्निस्तिष्ठतो हृदये शिवस्तिष्ठतो कण्ठे वसवस्तिष्ठन्तो वक्त्रे सरस्वती तिष्ठतो नासिकयोर्वायुस्तिष्ठतो नयनयोश्चन्द्रादित्यो तिष्ठेताम् ऋणयोश्विनो तिष्ठेताम् ललाटे रुद्रास्तिष्ठन्तो मूर्ध्यादित्यास्तिष्ठन्तो शिरसि महादेवस्तिष्ठतो शिखायाम् वामदेवस्तिष्ठतो पृष्ठे पिनाकी तिष्ठतो पुरतः शूले तिष्ठतो पार्श्वयो शिवाशङ्करो तिष्ठेताम् सर्वतो वायुस्तिष्ठतो ततो बहिः सर्वतो निर्ज्वालामाला परिमितस्तिष्ठतो सर्वेष्वङ्गेषु सर्वा देवता यथा स्थानम् तिष्ठन्तो माम् रक्षन्तो अस्मान् सर्वान् रक्षन्तो ॐ अग्निर्मे वाजिश्रियः वाग्हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि आयुर्मे प्राणे श्रियः प्राणो हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि सूर्यो मे चक्षुषि श्रियः
चक्षुरहृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रम् हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि आपो मे रेतसि श्रिताः वेदो हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि पृथिवी मे शरीरे श्रिता शरीरम् हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि ओषधि वनस्पतयो मे लोमसु श्रिताः लोमानि हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि इन्द्रो मे बले श्रितः बलगुम् हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि ईशानो मे मन्यो श्रितः मन्युरहृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि आत्मा आत्मनि श्रितः आत्मा हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि पुनर्म आत्मा पुनरायुगात् पुनः प्राणः पुनरागोतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः आराधितो मनुष्यैस्त्वम् सिद्धैर्देवासुरादिभिः आराधयामि भक्त्या त्वामाग्रहाण महेश्वरा आत्मा वहन्तु हरयः सचेतश्चेतैरश्वैः सह केतुमद्भिः आदाय वैर्बलमद्भिर्मनोज वैरायाहि शीघ्रम् महव्याय सर्वो ईशानमावाहयामि स्वामिन् सर्वजगन्नाथ यावत्पूजावसानकम् तावत्त्वम् प्रीतिभावेन लिङ्गेऽस्मिन् सन्निधिम् कुरु अस्य श्रीरुद्रस्य प्रश्नस्य अनुष्टुप्छन्दः अघोरऋषिः अमृतानुष्टुप्छन्दः श्रीसङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः स एष परमपुरुषस्य मृत्युञ्जयत्रम्बकरुद्रो देवता अग्निक्रतुजनमायामिष्टकायाम् सकलस्य रुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः विश्वोऽनुष्टुभः विश्वः पङ्क्तयः सप्तानुष्टुभोग्ये जगत्यो परमेष्ठे ऋषिः जगति छन्दः अस्माकम् सर्वेषाम् समस्तमानुष्यार्थे न्यासे विनियोगः ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः ॐ दर्शपूर्णमासात्मने तर्जनीभ्याम् नमः ॐ चातुर्मास्यात्मने मध्यमाभ्याम् नमः ॐ निरूढपशुबन्धात्मने अनामिकाभ्याम् नमः ॐ ज्योतिष्ठोमात्मने कनिष्ठिकाभ्याम् नमः ॐ सर्वकृतात्मने करतलकरपृष्ठाभ्याम् नमः ॐ अग्निहोत्रात्मने हृदयाय नमः ॐ दर्शपूर्णमासात्मने शिरसे स्वाहा ॐ चातुर्मास्यात्मने शिखायै वषड ॐ निरूढपशुबन्धात्मने कोजायहम् ॐ ज्योतिष्ठोमात्मने नेत्रत्रयाय ओषड सर्वकृतात्मने अस्त्राय भट भूर्भुवस्सुरोऽन्धः ध्यानम् आपाताननभस्थलान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसद्पूर्णेन्दुवान्तामृतैः हस्तोकामृतमेकमेशमनिशम् रुद्रानुवागाञ्जलन् ध्यायेदीप्सिद्धये ध्रुवपदम् विप्रोभिषिञ्चेत् शिवम् ब्रह्माण्डव्याप्तदेहाभसितहिमरुचाभासमाना भुजङ्गैः कण्ठे कालाह्रमर्धा कलितशशिखरा शृण्डकोदण्डहस्ताः द्रक्षारुद्राक्षभूषा प्रणितभयहरा शाम्भवा मूर्तिभेदाः रुद्राक्षी रुद्रसूक्तप्रकटितविभवानप्रियच्छन्दसौख्यम् कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु
शुद्धस्फटिकसङ्काशम् शुद्धविद्याप्रदायकम् शुद्धम् पूर्णञ्जलानन्दम् सदाशिवमहम् भजे च मे मयश्च मे प्रियञ्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे शीरञ्च मे लयश्च मरुतञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्रञ्च मे मित्रञ्च मे भयञ्च मे सुरञ्च मे शयनञ्च मे सोषा च मे सुदिनञ्च मे इडामे महोर्मदर्यज्ञनेर्बृहस्पतिरुत्थामदानि शगुंसुषद्विश्वे देवाः सोऽग्रवाचः पृथिविमातर्मामाहि गुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमगेन् देवेभ्यो वाचमद्यासुगुंशुश्रोषेण्याम् मनुष्येभ्यस्तम् मा देवा अवन्तु शोभायै पितरो न मदन्तो ॐ शान्तिः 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 ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यात इषः शिवतमा शिवम् बभूवते धनुः शिवाशरव्यायातवतया नो रुद्रमृडया याते रुद्रशिवा तनूरघोरा पापकाशिनी तयानस्तनुवासन्तमया गिरिशन्ताभिचाकशीः यामिषुम् गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवान् गिरित्रतान् कुरु माहि गुंसेः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुम् सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहेकश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रस्सु मङ्गलः मागुम् रुद्रा अभितो दिक्षुश्रिताः सहस्रशोमे गुम्हेण ईमहे असव्योपसर्पति नीलग्रीवो विलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वा भूतानि स दृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करम् नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्तियोर्ज्याम् याश्च ते हस्त इषवः पराता भगवो वपा वतत्यधनुस्त्वमुम् सहस्राक्षशतेषु ते निषेद्यशल्यानाम् मुखा शिवो नः सुमना भव विद्यन्धनुः कपर्दिनो विशल्यो बाणवागुम् उत अनेशम् नस्येष व आभुरस्य निषङ्गथिः याते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेहितम् श्रीशम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो
हिरण्यवाहवे सेनान्ये दिशाञ्च नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो रुद्रायातताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय कृन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो सिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्भ्यो धन्माविभ्यश्च वो नमो नम आतन्मानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रगुंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निशालेभ्यश्च वो नमो नम इषुकृद्भ्यो धन्मकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमश्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्मने च नमो गिरिशाय च शिपिविष्टाय च नमो मेढोष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च
नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय नमो मध्यमाय चापगल्भाय च नमो जघन्याय च मध्ययाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिमते च नमस्ते सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः भाग्याय च भाग्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः शस्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम ईरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय च लप्याय च नम ऊर्व्याय च सोर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमः वगुरमाणाय चाभिघ्नते च नम आक्षिदते च प्रक्षिदते च नमो हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः त्रापे अन्धसस्पदे दरिद्रन्नीललोहिता येषाम् पुरुषाणामेषाम् पशूनाम् माभेर्मा रोमो येषाम् किञ्चनाममत् या ते रुद्रशिवा तनोः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागो रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृणानो रुद्रो तनो मयस्कृधि क्षयद्वीराय नमसा विधेमते यच्छञ्चयोष्टमनुराय जय पिता तदस्यामरुद्रप्रणीतो मानो महान्तमुतमानो अर्भकम् मान उक्षन्तमुतमान उक्षितम् मानो वधेः पितरम् मोतमातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो गोषमानो वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते
आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रोह्यधा च नः शर्म यच्छद्विबर्हाः स्तुहि श्रुतम् गर्तसदय्युवानम् मृगन्न भीममुपहत्तुमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यम् ते अस्मन्निवपन्तु सेनाः हेतिर्वृणत्वपरित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुष्वमेढ्भस्तोकायतनयाय मृडया मेढोष्टमशिवतमशिवो नः सुमना भव रमे वृक्ष आयुधम् निधाय कृत्तिम् वसान आचरपि बिभ्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवः नास्ते सहस्रगुम् हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुम् सहस्रयोजने वधन्वानि तन्मसि अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाः शितिकण्ठाः शर्वा अधः क्षमाचराः नीलग्रीवाः शितिकण्ठादिवगुम् रुद्रा उपश्रिताः ये वृक्षेषु तस्मिन्नरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासर्कपर्दिनः ये अन्येषु विध्यन्ति पात्रेषु विपतो जनान् ये पथाम् पथिरक्षय ऐलमृदायव्युधः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः ये तावन्तश्च भूयागुंसश्च दिशो रुद्राविदस्थिरे तेषागुम् सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याम् येऽन्तरिक्षे ये दिवि येषामन्नम् वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु देयम् विष्णो यश्च नाद्वेष्टितम् भोजम्भे दधामि त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षेयमामृतात् यो रुद्रा अग्नौ यो अप्सु य ओषधेषु यो रुद्रा विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु नमोऽस्तु हि यस्विषः सुधन्वायो विश्वस्य क्षयति भेषजस्य रक्ष्वामहे सोमनसाय रुद्रन्नमाभिर्देवमसुरन्दवस्य अयम् मे हस्त्वा भगवान् अयम् मे भगवत्तरः अयम् मे विश्वभेषजोऽयम् शिवाभिमर्शनः एते सहस्रमयुतम् वाशानुर्जामर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानाम् ग्रन्थरुद्रो माविषान्तकः येनान्येनाप्यायस्व सदाशिवो विष्णो सजोषसे मा वर्धन्तो वाङ्गिरः युम्नैर्वाजभिरागतम् आयश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीरिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुमश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तम् च महाधीरम् च मे वाक्च मे मनश्च
सहश्च मायुश्च मे जरा च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोपुंसि च मे शरीराणि च मे ज्येष्ठ्यम् च माधिपत्यम् च मे मन्यश्च मे भामश्च मे मश्च मेऽम्भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वश्मा च मे द्राघुजा च मे वृद्धम् च मे वृद्धिश्च मे सत्यम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वशश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातम् च मे जनिष्यमानम् च मे सोक्तम् च मे सुकृतम् च मे वित्तम् च मे वेद्यम् च मे भूतम् च मे भविष्यच्च मे सुगम् च मे सुपथम् च मरुद्धम् च मरुद्धिश्च मे कृप्तम् च मे कृप्तिश्च मे मदिश्च मे सुमदिश्च मे च मे मयश्च मे प्रियम् च मे नु कामश्च मे कामश्च मे सोमनसश्च मे भद्रम् च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणम् च मे यन्ता च मे भर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वम् च मे महश्च मे संविच्च मे ज्ञात्वम् च मे सोश्च मे प्रसोश्च मे सीरम् च मे लयश्च मरुतम् च मे मृतम् च मे यक्ष्मम् च मे नामयच्च मे जीवादुश्च मे दीर्घायुत्वम् च मे नमित्रम् च मे भयम् च मे सुगम् च मे शरणम् च मे सोषा च मे सुदिनम् च मे ऊर्ज मे सोनृता च मे पयश्च मे रसश्च मे घृतम् च मे मधु च मे सग्धिश्च मे सपीतिश्च मे घृशिश्च मे वृष्टिश्च मे दैत्रम् च महोद्भिर्यम् च मे रजिश्च मे रायश्च मे पुष्टम् च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णम् च मे पूर्णतरम् च मे क्षितिश्च मे गोयवाश्च मेऽन्नम् च मे क्षुश्च मे प्रेहयश्च मे यवाश्च मे माशाश्च मे गिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामागाश्च मे नीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यम् च मे यश्च मे शेषम् च मे द्रवश्च मे श्यामम् च मे लोहम् च मे अग्निश्च महापश्च मे वीरुधश्च नष्टपत्स्यम् च मे निष्टपत्स्यम् च मे ग्राम्याश्च मे पशुज्ञानकल्प वित्तम् च मे वित्तिश्च मे भूतम् च मे भूतिश्च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विश्वश्च म इन्द्रश्च मे अश्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवे च म इन्द्रश्च मे तर्क्षम् च म इन्द्रश्च मे द्योश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे पुंसश्च मे रश्मिश्च मे दाभ्यश्च मेऽधिपतिश्च मम पुंसश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे वरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थे च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुतुग्रहाश्च मे दिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हार्योधनश्च मे
विद्मश्च मे परेश्च मे वेदिश्च मे धिष्णियाश्च मे सुजश्च मे जवसाश्च मे ग्रावाणश्च मे पुरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभृच्च माधवनेजश्च आग्नेध्रम् च मे हविर्धानम् च मे ग्रहाश्च मे सतश्च मे पुरोडाशाश्च मे पचताश्च मे बभृधश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे शक्वरेरङ्गुलज्योतिषश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतुश्च मे व्रतम् च मे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रविश्च मे त्रवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे दुर्यवाच्च मे दुर्यौही च मे पष्ठवाच्च मे पष्ठौही च म उक्षा च मे वशा च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पता गश्रोत्रै यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे द्वादश्च प्रथमश्च बीजश्च क्रतुश्च सुमश्च मूर्धाश्च व्यष्टिश्चान्द्यानश्चाद्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुत्थामदानिशपुंसषद्विश्वे देवासोत्तवाजः पृथिवीमातर्वामाहि पुंसेर्मधुमनिष्ये मधुजनिष्ये मधुमक्षामि मधुमदिष्यामि मधुमदेन् देवेभ्यो वाचमुद्याशपुंशुश्रूषेण्याम् मनुष्येभ्यस्तम् मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्तिः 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 ॐ अग्निहोत्रात्मने हृदयाय नमः ॐ दर्शपूर्णमासात्मने शिरसे स्वाहा ॐ चातुर्मास्यात्मने शिखायै वषट् ॐ दिनोडपशुबन्धात्मने कवचाय हुम् ॐ ज्योतिष्ठोमात्मने नेत्रत्रयाय भूषण सरलवृत्तात्मने अस्त्राय फट ूर्भुवस्वरोऽपिमोकः शुद्धस्फटिकसङ्काशम् शुद्धविद्याप्रदायकम् शुद्धम् पूर्णम् चिदानन्दम् सदाशिवमहम् भजे ॐ जातवेदसे सुनवामसोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धम् दुरितात्यग्निः तामग्निवर्णान् तपसाज्वलम् देम् वैरोचनीम् कर्मफले दुर्गाम् देवीगुं शरणमहम् प्रपद्ये सुतनसितर अग्ने त्वम् पारयानभ्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वे बहुला न उर्वे भवातो विश्वानि
यो दुर्गः जातवेदस्यन्धन्ननामादुरितादिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकम् बोद्धविता तनूनाम् मृतनाजितगो सहमानमुग्रमग्निगोः वेम परमात्सदस्तात् स नः परषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्योषिकमेड्यो अध्वरेषु सनाच्चहो कानव्यश्च सत्से स्वाञ्जाग्ने तनुवम् विप्रयस्वास्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमयजो निषिक्तम् तवेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमपि संवसानो वैष्णवेल्लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् संसमिद्युवसे वृषन्नग्ने विश्वान्यर्य इडस्पदे समिध्यसे स नो वसून्याभरा सङ्गच्छध्वम् संवदध्वम् सम्भो मनांसि जानताम् देवाभागै यथा पूर्वे सञ्जानाना उपासते समानो मन्त्रः समितिः समानी समानम् मनःसहदित्तमेषाम् समानम् मन्त्रमभिमन्त्रये समानेन वो हविषा जुहोमि समाने वागोतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वस्सु सहासति ॐ नमो ब्रह्मणे नमो अस्मभ्यये नमः पृथिव्यै नमो ओषधीभ्यः नमो वाजे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः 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 आधर्गेर्भिर्यदतो न ऊनमाप्यायय हरिवो वर्धमानः यदा स्तोत्रभ्यो महि गोत्रारुजासि भूयष्ठवाजो अधदे स्याम ब्रह्म प्रावाजिष्मदन्नो माहासीत् ॐ शान्तिः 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 ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय नटराज शुभकरा शशिशेखरा त्रिपुरहरो
शशिशेखरा त्रिपुरहरो सूर्यचन्द्र प्रलयाग्नि नेत्रधर सूर्यचन्द्र प्रलयाग्नि नेत्रधर शक्ति सहित शिव नटन मनोहर शक्ति सहित शिव नटन मनोहर भोला हर हर भोला शिव शिव भोला शंकर भोला शैलेश्वर हर विश्वंभर हर शैलेश्वर हर विश्वंभर हर भोला शंकर भोला हर भोला शंकर भोला सूर्य चंद्र प्रलयाग्नि नेत्रधर सूर्य चंद्र प्रलयाग्नि नेत्रधर शक्ति सहित शिव नटन मनोहर शक्ति सहित शिव नटन मनोहर भोला हर हर भोला शिव शिव भोला शंकर भोला हर भोला शंकर भोला हर भोला शंकर भोला शैलेश्वर हर विश्वंभर हर शैलेश्वर हर विश्वंभर हर भोला शंकर भोला हर भोला शंकर भोला सूर्य चंद्र प्रलयाग्नि नेत्रधर सूर्य चंद्र प्रलयाग्नि नेत्रधर शक्ति सहित शिव नटन मनोहर शक्ति सहित शिव नटन मनोहर नटन मनोहर नटन मनोहर नटन मनोहर शक्ति सहित शिव नटन मनोहर शक्ति सहित शिव नटन मनोहर भोला हर हर भोला शिव शिव भोला शंकर भोला हर भोला शिव शिव भोला हर हर भोला शंकर भोला ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय चंद्रशेखरा नमः शिवाय नंदिवाहना नमः शिवाय
कर हर बम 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 भोला। हवा भयंकर गिरिजा शंकर धिमि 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 तक नर्तन खेला। ये शिव शंकर शशांक शेखर हर बम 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 भोला। हवा भयंकर गिरिजा शंकर धिमि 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 तक नर्तन खेला। हर शिव शंकर शशांक शेखर। ओम नमः शिवाय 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 ओम नमः शिव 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 शिवाय नमो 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 हर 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 ओम नमः शिवाय हर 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 ओम नमः शिवाय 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 ओम शिव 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 शिवाय नमो शिव शिव शिवाय नमो शिव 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 शिवाय नमो शिव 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 शिवाय नमो हर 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 हराय नमो हर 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 हराय नमो हर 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 हराय नमो हर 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 हराय नमो शिव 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 शिवाय नमो शिव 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 शिवाय नमो शिव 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 शिवाय नमो शिव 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 शिवाय नमो हर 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 ओम नमः शिवाय हर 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 ओम नमः शिवाय हर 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 ओम नमः शिवाय शिव
शंकर भोला हर भोला शंकर भोला शैलेश्वर हर विश्वंबर हर शैलेश्वर हर शैलेश्वर हर विश्वंबर हर भोला शंकर भोला भोला शंकर भोला हर भोला शंकर भोला भोला शंकर भोला सूर्य चंद्र प्रलयाग्नि नेत्रधरा सूर्य चंद्र प्रलयाग्नि नेत्रधरा शक्ति सहित शिव नदन मनोहरा शक्ति सहित शिव नदन मनोहरा भोला शंकर भोला भोला शंकर भोला शिव भोला शंकर भोला शैलेश्वर हर विश्वंबर हर शैलेश्वर हर विश्वंबर हर भोला शंकर भोला शिव भोला शंकर भोला सूर्य चंद्र प्रलयाग्नि नेत्रधरा सूर्य चंद्र प्रलयाग्नि नेत्रधरा शक्ति सहित शिव नदन मनोहरा शिव शक्ति सहित शिव नदन मनोहरा नदन मनोहरा शिव नदन मनोहरा शक्ति सहित शिव नदन मनोहरा भोला शंकर भोला शिव भोला शंकर भोला शैलेश्वर हर विश्वंबर हर शैलेश्वर हर विश्वंबर हर सूर्य चंद्र प्रलयाग्नि नेत्रधरा सूर्य चंद्र प्रलयाग्नि नेत्रधरा शक्ति सहित शिव नदन मनोहरा शिव शक्ति सहित शिव नदन मनोहरा शक्ति सहित शिव नदन मनोहरा नदन मनोहरा शिव नदन मनोहरा शिव नदन मनोहरा शिव नदन मनोहरा शिव शक्ति सहित शिव नदन मनोहरा भोला हर भोला शिव भोला शंकर भोला